सर्वमेतद्वृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवा स्वयमेवात्मनात्मानं विद्धत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुम् अर्हस्य शेषेण दिव्यात्मा विभूतया याभिर्विभूतिभिर्लोकान् एवां स्वं व्याप्य तिष्ठसि कथं विद्यामहं योगस्त्वं तदा परिचिन्तयामि केषु केषु च भावेषु चिन्तयसि भगवान् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्यात्मविभूतया प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुणाकेश सर्वभूतस्थितः अहमादिश्च मध्यं च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां समवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणारहम् परोदशां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसाम् अस्मि सागर महर्षिणं भृगुरहं गिरामस्मि एकक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालया अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनि उच्चैश्रवस्य अश्वानां विद्धि माम् अमृतोद्भवाम् ऐरावतं गजेन्द्राणां नराणां च नराधिप आयुधानाम् अहं वज्रं धेनूनाम् अस्मि कामधु प्रजनश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकी अनन्तश्चास्मि नागानां वरुणस्यादशामहं पितॄणाम् अर्यमाश्चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतमहं मृगाणां च मृगेन्द्रोऽहं वैनतैश्च पक्षिणां पवतामस्मि रामाशास्त्रवृतमहं जषाणां मकरश्चास्मि स्रोतसामस्मि जानवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मात्मविद्यानां पादं प्रवदतामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्व सामसिकस्य च अहमेवाक्षयो कालो दाताहं विश्वतो मुख मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीवाक्च नारीणां स्मृतिर्मेधा त्रिदिक्षमा बृहत्सामा तथा साम्ना गायत्री छन्दसामसि मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकर
द्यूतं चलतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि यवसोऽस्मि सत्त्वं सत्त्ववतामहं वृषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनाम् अप्यहं व्यास कविनां कुशुनां कवि दण्डो दमयतामस्मि वीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्य मया भूतं चराचरं नान्तोऽस्मि मम दिव्यानां विभूतीनां परन्तप एष तोद्देश्यतः प्रोक्तो विभूतिर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमदुर्जितमेव वा तत्तदेवावगच्छतं मम तेजोंश सम्भव अथवा बहुनैतेन किं जातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। अनिता अथ विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् अध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वतः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभु योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोत्तरसहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् ऐश्वर्यमारुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत अहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्चान्यद् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्यामि योगमैश्वरम्। सञ्जय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरि रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यमेकोदयायतम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्योगपदचिता यदि वा सदृशो सा भासयतस्य महात्मना तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तम् अनेकदा पश्यते वा देवस्य शरीरे पाण्डवस्तदा ततः
विस्मयाविष्टो हष्टरोमा धनञ्जय प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबहुधरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरूपे किरीटिनं गदिनं चक्रिणं च तेजोरश्मिं सर्वतो दीप्तिमन्तं पश्यामि त्वं दुर्निरीक्ष्यं समन्तं दीप्तानलोकाद्युतिमाप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषमतोऽस्मि अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यवा पृथिव्यो इदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वं सुरसङ्गा विशन्ति केचित् भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गा स्तुवन्ति त्वं स्तुतिभिः पुष्कराभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्वरो मारुतश्चाश्वपाश गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ति त्वं विश्वमताश्वरे सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबहुरूपादं बहुधरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाः नाभस्पर्शं दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्रव्यथितान्तरात्मा दैत्यं न विन्दामि क्षामं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वं धृतराष्ट्रस्य पुत्र सर्वे सहैवावनिपालसङ्गै भीष्मो द्रोणसूत्रपुत्रस्तथासौ सहास्मदीयन् अपि योधमभ्यन् वक्त्राणि ते त्वर्णमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यते शून्यतेरुत्तमाङ्गै यथा नदीनां बहवो भूवेगा समुद्रमेव विमुखालवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्राणि प्रविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेग तथैव नाशाय विशन्ति लोका तवापि वक्त्राणि समृद्धवेगा लीलीयसेग्र समाना समन्तात् लोकान् समाग्रान् वदनैर्ज्वलद्भिः तेजो विराप्यो रजतः समग्रं
वासस्तवोग्र प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपो नमोऽस्तु तदेव वर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव पवित्रम्। श्रीभगवानुवाच कालोऽस्मि लोक क्षयकृत् प्रवृत्तो लोकान् समाहर्तुमिह प्रवृत्त ऋतेऽपि त्वं न भविष्यन्ति सर्वे येव स्थिता प्रत्यनीकेषु योधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राजन् समृद्धम् मय्येवेते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचि द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतं त्वां जहिमाव्यतिष्ठ युधस्व ज्योतिः सरणे सपत्नान्। सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीता प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहर्षत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यांति च सेतसङ्गा कस्माच्च मित्रेण नमेरन् महात्मन् ज्ञेयसि ब्रह्मरूपि आदिकृतित्वे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्परं यत् त्वमादिदेव पुरुषः पुराणस्त्वमस्य विश्वस्य परं निदानं वेदास्य वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपं वायुर्यमोऽग्निवरुणः शशाङ्क प्रजापतिस्त्वं प्रतिमां प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् ततः पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यात्मिति विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वं सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हि सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमासत्कृतोऽस्मि विहारशय्यासनभोजनेषु एको तवाप्योच्यते समक्षं तत्क्षामये त्वम् अहमप्रमेयम् प्रीतासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽथ अधिकोऽधिकोऽन्यं लोकत्रयेभ्यः प्रतिभा प्रभावः तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वां महिमीश्वरमीढमीढ्यं पितेव पुत्रस्य सखेव सख्यु प्रिया प्रियाराहसि देव सोढुम् अदृष्टपुरं हृषितोऽस्मि दृष्ट्वा भयेन च व्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहु भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं
रूपं परं दर्शनात्मयोगं तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वे न वेदयज्ञाध्ययनेन दानैर्न च क्रियाभिर्न च तपोभिरुग्रैः एवं रूपं शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्ररीर मादेव्यथा मां च विमूढभावो दृष्ट्वा रूपं घोरमीड्रीतमेदं व्यपेतविप्रीतिमानः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इति अर्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूय आश्वासयामास च पीतमेनं भूत्वा पुनः सौम्य वापुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्त सचेता प्रकृतिं गता श्रीभगवानुवाच सुदुर्दर्शनमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेजया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विदुर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म किन्मत्परमो मद्भक्ता सङ्गवर्जिता निर्वैर सर्वभूतेषु यः समाम्नीति पाण्डव इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। Krishna Krishna Hare Hare हरे राम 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 हरे अथ भक्ति योगो न द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र ममचिन्त्यं च कूटस्थम् अचलं ध्रुवं सन्न्यम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूत इति रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्रस्था मृत्युसंसारसागरात्
भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्यैव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्यैव अथ ऊर्ध्वं न संशय अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यथ समर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्म फलत्यागम् ततः कुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ज्ञानात् कर्म फलत्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रय करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखैषमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितः मनो बुद्धिर्मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगे मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयो शीतोष्ण सुख दुःखेषु समासङ्गे निवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर् भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तस्तेऽतीव मे प्रियः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम राम राम। अथ क्षेत्र विभागयोगो नाम त्रयोदशोऽध्यायः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विद्। क्षेत्रज्ञं चापि मां वेत्ति सर्वक्षेत्रेषु भारत। क्षेत्रज्ञयोर्ज्ञानं तज्ज्ञानं मतमं मम। तत्क्षेत्रं यच्च यादृक् यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैर्कृते ब्रह्मसूत्रपदश्चैव हेतुमद्भिर्विनिश्यते। महाभूतान्यहङ्कारो
बुद्धिरव्यक्तम् इव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचर इच्छा द्वेष सुखं दुःखं सङ्गातचेतना धृति एतत् क्षेत्रसमासेन सविकारम् उदाहृतम् अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्ग पुत्रधारागृहादिषु नित्यं च समचित्तत्वम् इष्टानुष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवत्वम् अरतिर्ज्ञानसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानात् दर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सदुच्यते सर्वतः पाणिपादं च सर्वतोक्षशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणमासं सर्वेन्द्रियविवर्जितम् असक्तं सर्ववृक्षैव निर्गुणं गुणभोक्त च बह्यन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं शान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभृत्तं च तज्ज्ञेयं ग्रसिष्णु तव विष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं विधि सर्वस्य विशिष्टम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञानं मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकृत्यैव हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदा सद्योनिजन्मसु उपद्रेशानुमन्ताश्च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽस्मि न भूयोऽभिजायते ध्यानेन आत्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्त श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणा यावत् सञ्जायते कञ्चित् सत्त्वं यत् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञ संयोगात् तद्वेत्ति भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं य पश्यति स पश्यति
समं पश्यति सर्वत्र समवस्थितमीश्वर नान्यस्त्यात्मनात्मानं ततो यान्ति परां गतिं प्रकृतिर्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूत पृथक् भावम् एकस्थानुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते यथा अनादित्यं निर्गुणस्त्वात् परमात्मा अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यं यदाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयतेक कृत्स्नं लोकम् इमं रवि क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशति भारत क्षेत्रक्षेत्रज्ञयोरेव अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे क्षेत्रविभागयोगो नाम त्रयोदशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। अथ गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिं मतो गता इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमागता सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्म महद्योनिर् अहं बीजं प्रदपिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहनमव्ययम् तत्सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि कृष्णसङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिर्तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूयः सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभ प्रवृत्तिरारम्भ कर्मारम्भसमस्रः रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च
तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृ तदुत्तममिदं लोकम् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणा सुकृतस्याहु सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसा फलम् सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तस्थो अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारम् यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति गुणानेतानि वेति च तेनेह समुद्भवान् जन्म मृत्यु जरा दुःखै विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभु किमाचार कथं चैतां स्त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न वेत्ति सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो गुणयो न विचार्यते गुणा वर्तन्त इत्येव यो वैतिष्ठति नेङ्गते समदुःख सुख स्वस्थ समलोष्टाश्मकाञ्चन तुल्यप्रिय प्रियो धीरः तुल्यनिन्दात्मसंस्थितः मानापमानयोस्तुल्य तुल्यो मित्रारिपक्षयो सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीतैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्णा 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 हरे हरे राम राम हरे अथ पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणा प्रवृद्धा विषया प्रबाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः
तमेव चार्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसिता पुराणी निर्माणमोहाजितसङ्गदोष आध्यात्मनित्या विनिवर्तकामं द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गे गच्छन्त्यमूढा परमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूत सनातन मनसष्टा इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वर गृहीत्वैतानि संयाति वायुर्गन्धानि वाश्रयात् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्रहणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्त्यज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसा यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्युन्मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वा सोमो भूत्वा रसात्मकम् अहं वैश्वानरो भूता प्राणिनां देहमाश्रिता प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमापोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तविद्वेदविदेव चाहम् त्वामिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतम् यो लोकत्रयमाविश्य विभृत्य व्यय ईश्वर यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमम् अतोऽस्मि लोके देवे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे। अथ देवासुर विभागयोगो नाम षोडशोऽध्यायः। श्रीभगवानुवाच अभयं सर्वसंशुद्धिर्ज्ञानयोगव्यवस्थितः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशनम् दया भूतेषु लोलुप्त्वम् मार्दवं हरिराचाफलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवम् अभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य
पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबध्यासुरीमता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूत सर्वलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनानां विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परं सम्भूतं किमन्यत् कामहैतुकम् एतान् दृष्ट्वमवष्टभ्य नष्टात्मानोत्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षाय जगतो हिता कामाश्रित्य दुष्पूरम् दम्भमानमदान्वितं मोहात् गृहीत्वा ग्रहान् प्रवृत्ति मोहात् गृहीत्वतस्ग्रहान् प्रवर्तन्ते शुचिव्रता चित्तामपरिमेयं च प्रलयन्तम् उपाश्रिता कामोपभोगपरमा एतावत् इति निश्चिता आशापाशशतैर्बुद्धा कामक्रोधपरायणा इहन्ति कामभोगार्थान् अन्ययीनार्थसञ्चयान् इदम् आद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्ति नमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्न्यस्यापरानपि ईश्वरोऽहम् भोगी सिद्धोऽहं बलवान् सुखी आर्योऽभिजानवान् अस्मि कोऽन्योऽस्ति समदृशो मया यक्ष्यतस्यामि मोदिस्य विद्यज्ञानं विमोहिता अनेकचित्त विभ्रान्त मोहजालसमावृता प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा दानमानमदान्विता यजन्ते नाम यज्ञस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता मामात्मा परदेहेषु तानाहं द्विषता क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्न मूढा जन्मानि जन्मनि मामपाप्येव कौन्तेय ततो यान्त्यधमागतिम् त्रिविधं नरकस्येयं द्वारं नाशनमात्मना कामक्रोधस्तथा लोभस्तस्मादेतत्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारैस्त्रिभिर्नर आचार्यत्यात्मनः श्रेयस् ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारत न स सिद्धिम् अवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं परमानं ते कार्यमेव उपस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुं विहारसि इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे देवासुरविभागयोगो नाम षोडशोऽध्यायः। अथ श्रद्धात्रियविभागयोगो नाम सप्तदशोऽध्यायः।
अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वम् आहोरजस्तमम्। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसा प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ता कामरागबलान्विता कर्षन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तशरीरस्थं तान् विद्यासुरनिष्कषा। आहारसत्त्वापि सर्वस्य त्रिविधो भवति प्रिया यज्ञस्तपः यथा दानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रतिविवर्धना रस्या स्निग्धा स्थिरहृद्या आहारा सात्विकप्रिया कट्वं ललवणस्तूष्णं तीक्ष्णरुक्षविदाहिना आहारा राजसश्चेष्टा दुःखशोकामयप्रदा यातयामं गतरसं पूतिपुर्यश्रितं प्रयत् उचिष्टम् अपि चामेत्यं भोजनं तामसा प्रियम् अफलाकाङ्क्षिभिर्योगो विद्धिष्टो यज्यते यश्च मे वेत्ति मनः समाधाय स सात्विक। अभिसन्धाय तु फलं दम्भार्थम् अपि चैव यत् इष्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजस। विधिहीनम् असृष्टानं मनसहीनम् अदक्षिणं श्रद्धावहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्रज्ञा भोजनं शौचमार्जवं ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्वं प्रियतं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनप्रसादः सौम्यत्वं मौनमात्मा विनिग्रहः भावसंसिद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारं मनमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं जलमध्रुवं मूढग्राहेणात्मनो यत् क्रीडया क्रियते तपः परस्योत्सादनार्थं वा ततामसमुदाहृतं दातव्यम् इति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिशिष्टं तद्दानं राजसं स्मृतम्। अदेशकाले यद्दानम्
अपत्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदायितम् ॐ तत्सदिति निर्देशं ब्रह्मणस्त्रिविधं स्मृता ब्रह्मणस्तेन वेदाश्च यज्ञश्च विहिता पुरा तस्मात् ॐ इति उदाहृत्य यज्ञदान तपक्रिया प्रवर्तन्ते विधानेक्ता सततं ब्रह्मवादिनां तदित्यानाभिसन्धाय फलं यज्ञ तपक्रिया दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सशब्द पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयम् सदित्येवाभिधीयते अश्रद्धया कृतं दानं तपस्तप्तं कृतं च यत् असत्युच्यते पार्थ न च तत् प्रेत्यनो इह इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो श्रद्धात्रयविभागयोगो सप्तचतुष्टयाः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। अथ मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा। त्याजं दोषविदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदान तपः कर्म न त्याजन्मिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदान तपः कर्म न त्याजं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणः। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यास कर्मणो नोपपद्यते। मोहातस्य परित्याग तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्। स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन। सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशले नानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यं
त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणं फलम् भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवाङ् मनोभिर्यत् कर्म प्रारभते नृज न्यायं वा विपरीतं वा पञ्चैते तस्य हेतव तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मति यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हित्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म च कर्तेति त्रिविधः कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वशृणुतान्यपि सर्वभूतेषु येनैकं भावम् अव्ययम् ईक्षते अविभक्तं विभक्तेषु तज्ज्ञानं वेत्ति सात्विकम् पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं वेत्ति राजस यत्तु कृत्स्नविदेकस्मिन् कार्ये सत्यमैकृतम् अतत्त्वात्तद्बदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तदा गुणावृतम् अनुबन्धं क्षयं हिंसान् अनपेक्ष च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नाहङ्कारी मृत्युत्साहमत्ववित्तः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सु लब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसा परिकीर्तितः अयुक्तः प्राकृतः स्तब्धः षठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणत्रैविधं गुण प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च विवृत्तिं च कार्ये कार्ये भयाभये बन्धं मोक्षं च ये वेति बुद्धि सा पार्थ सात्विकी यया धर्मम् अधर्मं च कार्यं च कार्यमेव च अयथावत्य ज्ञानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तामसावृता
सर्वार्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी धृत्यायया धारयते मनः प्राणेन्द्रियक्रिया योगेन व्यभिचारेण दित्ति सा पार्थ सात्विकी यया तु धर्म कामार्थान् विद्या धारयतेऽर्जुन प्रसंगेन परं काक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुच्यति दुर्मेधा धृति सा पार्थ तामसी सुखं त्वदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासद्रमते यत्र दुःखान्तं च निगच्छति यदग्रे विषमिव परिणामे मृतोपमा तत्सुखं सात्विकं प्रोक्तम् आत्मा बुद्धि प्रसादजम् विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मना निद्रालस्य प्रमादोऽर्थं तत्तामसमुदावृतम् न तदस्ति पृथिवीयां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यान्त्रिभिर्गुणैः ब्रह्मणः क्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावा प्रभवैर्गुणैः शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजोदिते दाक्षं युद्धे चाप्यपलायनं ध्यानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिको रक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रापि च स्वभावजं स्वेच्छे कर्मण्यभिरतः संसिद्धिरवतिर्नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तच्छृणु यत्र प्रवृत्तिभूतानां येन सर्वम् इदं ततं स्वकर्मणां तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मस्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्निवावृता असक्त बुद्धि सर्वत्र जितात्मा विगतस्पृह नैष्कर्म्य सिद्धि परमा संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म यथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विश्वधिया युक्ता विद्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो व्यदस्य च विविक्तसेवी लघ्वाशी यत्त्वा कायमानस ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितम् अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममो शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु
मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रितः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परा बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चैतन्त्वमहङ्कारान् श्रेयोऽसि विनक्ष्यसि यदहङ्कारम् आश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यते स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यावशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यानम् गुह्याद् गुह्यतरं मया विमृश्यैतदशेषेण यदिच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वच इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्ष्यिष्यामि मा शुच इदं ते न तपस्काय न भक्ताय कदाचन न चाशुषवे वाच्यं न च मां योऽभ्यसूयते यैरं परमं गुह्यं तद्भक्तेष्वभिधास्यते भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशया न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमभयो ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मति श्रद्धावाननसूयश्च शृणुयादपि यो नर सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणा केचिदेतुच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोह प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्ध्वा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमेममशोषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुत्वानि गुह्यमहं परम् योगं योगेश्वरात् कृष्णात्
साक्षात् कथयता स्वयं राजन् संस्मृत्य संवादं निदमद्भुतं केशवार्जुनयोः पुण्यं पश्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अत्यद्भुतं हरे विस्मयो मे महान् राजन् पश्यामि च पुनः पुनः यत्र योगेश्वर कृष्ण यत्र पार्थ धनुर्धर तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम। ओम इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 श्री कृष्णार्पणमस्तु। ग्रंथराज श्रीमद् भागवत महापुराण की जय। ग्रंथराज श्रीमद् भगवद गीता मात की जय। वेदव्यास महाराज की जय। श्रीला प्रभुपाद की गौर प्रेमानंदे।